अपी चावेक्ष्या न विकम्पितुम् अर्हसि। धर्म्याथि युद्धात् श्रेयः अन्यत् क्षत्रियस्य न विद्यते। उपपन्नम् स्वर्गद्वारम् अपावृतम्। सुखिनः क्षत्रियः पार्थ लभन्ते युद्धम् ईदृशम्। ततः स्वधर्मं कीर्तिं च हित्वा पापं अवाप्स्यसि। च अपि भूतानि कथ्यष्यन्ति ते अव्यया। संभावितस्येच अकीर्तिः मरणात् अतिरिच्यते। यातृणात् उपरतं मंस्यन्ते त्वां महारथा। येषां च त्वं बहुमताः भूत्वा यास्यसि लाघवम्। तादां च बहून वदिष्यन्ति तव अहिता। निन्दन्तः त्वसामर्थ्यं ततः दुःखकरं नु किम्। हवा प्रापस्यसि स्वर्गं जित्वा वा भोक्ष्यसे महि। तस्मात् उत्तिष्ठ कौन्तेय युद्धाय कृत निश्चय। सुख दुःखे समे कृत्वा लाभालाभ जया जयो। ततः युद्धाय युज्यस्व नैवं पापं अवाप्स्यसि। ते अभिहिता सांख्ये बुद्धिः योगे तु इमां शृणु। बुद्धया युक्तः यया पार्थ कर्मबन्धं प्रहास्यसि। अभिक्रमनाशः अस्ति प्रत्येवाय न विद्यते। स्वल्पम् अपि यस्य धर्मस्य त्रायते महताः आ